प्यारे भक्तों, हिंदू धर्म शास्त्रों में मंत्रों को विशेष स्थान दिया गया है। मंत्र की शक्ति से किसी भी कार्य को या अपनी किसी भी मनोकामना को पूरा किया जा सकता है। आज हम आपको सप्ताह के पहले दिन देवों के देव महादेव का एक ऐसा मंत्र देने वाले हैं जो आपका हर दिन मंगलमय बना देगा। इस पूरे सप्ताह आपको केवल खुशियाँ प्राप्त होंगी। यदि आपके पास धन का अभाव है तो वह भी दूर हो जाएगा। आप अपने हर कार्य में सफलता प्राप्त करोगे। बस आपको आज महादेव के इस मंत्र को 108 बार जाप करना है। 108 बार इस मंत्र को जाप करते ही आप पर महादेव की ऐसी कृपा होगी कि आपके जीवन की हर स्थिति बदल जाएगी। चारों तरफ से केवल सुख ही सुख होगा। किंतु यदि किसी कारण से आप इस मंत्र को जप करने में असमर्थ हैं तो इस मंत्र को आज अपने मोबाइल में लगाकर 108 बार अवश्य सुने। याद रखना, यह सप्ताह का पहला दिन सबसे महत्वपूर्ण दिन होता है, क्योंकि आज के दिन से ही आपके पूरे सप्ताह की शुरुआत होती है। इसलिए इस मंत्र को पूर्ण रूप से 108 बार आज आपको अवश्य सुनना है, तभी आपको इसका लाभ मिलेगा। तो चलिए इस मंत्र की शुरुआत करते हैं। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु, अहं धनवान् भवामि।
भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि।
भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि।
भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ
सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि।
भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ
सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ
सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि।
भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ
सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ
सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि।
भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि। भोलेनाथ सप्ताहे सर्वे कार्याः समाप्ताः भवन्तु अहं धनवान् भवामि।